पञ्चनद्यः सरस्वतीमपि सस्रोतसः कास्तानि खङ्गिणः ते खाग्भुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि सस्रोतसः कास्तानि खङ्गिणः ते खाग्भुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि सस्रोतसः कास्तानि खङ्गिणः ते खाग्भुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि सस्रोतसः कास्तानि खङ्गिणः ते खाग्भुसहस्रयोजने वधन्वानि तन्मसि। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। ॐ पञ्चनद्यः सरस्वतीमपि सस्रोतसः कास्तानि खङ्गिणः ते खाग्भुसहस्रयो। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः बृहस्पतिर्दधातु। आदौ कर्मारम्भे शान्तिसूक्तं पठेत्। ॐ भद्रं कर्णेभिः शृण्वन्तु वाग्गुंशस्तनूः